ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 12 श्लोक 3। हा हा विभो, हा हा विभो, जलम् अहं न्यपिबम्, जलम् अहं न्यपिबम्, जलमहं न्यपिबम्, जलमहं न्यपिबम्, पुरस्तात् पुरस्तात्। हा हा विभो जलमहं, हा हा विभो जलमहं न्यपिबं पुरस्तात्, न्यपिबं पुरस्तात्। हा हा विभो जलमहं न्यपिबं पुरस्तात्, हा हा विभो जलमहं न्यपिबं पुरस्तात्। अद्य अपि अद्यापि अद्यापि मज्जति मही, मज्जति मही। किम् अहं करोमि, किम् अहं करोमि, किमहं करोमि, किमहं करोमि। अद्यापि मज्जति मही, अद्यापि मज्जति मही। किमहं करोमि, किमहं करोमि। अद्यापि मज्जति मही, किमहं करोमि, अद्यापि मज्जति मही। किमहं करोमि। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। इत्थम् इत्थं त्वत् अङ्घ्रियुगलं, त्वत् अङ्घ्रियुगलं, त्वदङ्घ्रियुगलं, त्वदङ्घ्रियुगलम्। इत्थं त्वदङ्घ्रियुगलं, इत्थं त्वदङ्घ्रियुगलं। शरणं यतः अस्य, शरणं यतः अस्य, शरणं यतोऽस्य, शरणं यतोऽस्य। इत्थं त्वदङ्घ्रियुगलं, इत्थं त्वदङ्घ्रियुगलं। शरणं यतोऽस्य, शरणं यतोऽस्य। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य, इत्थं त्वदङ्घ्रियुगलं। शरणं यतोऽस्य। नासापुटात् नासापुटात् सम्भवः, सम्भवः। नासापुटात् सम्भवः, नासापुटात् सम्भवः। शिशुकोलरूपी, शिशुकोलरूपी। नासापुटात् सम्भवः, नासापुटात् सम्भवः। शिशुकोलरूपी, शिशुकोलरूपी। नासापुटात् सम्भवः, शिशुकोलरूपी। नासापुटात् सम्भवः, शिशुकोलरूपी। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी। हा हा विभो जलमहं न्यपिबं पुरस्तात्, अद्यापि मज्जति मही। किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं, शरणं यतोऽस्य। नासापुटात् सम्भवः, शिशुकोलरूपी।